इयम् आकाशवाणी। सम्प्रति वार्ता श्रूयन्ताम्। प्रवाचकः परमानन्द झा। प्रथमं मुख्य वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य पूर्वाह्णे 11 वादने तमिलनाडोः डॉ MGR आयुर्विज्ञान विश्वविद्यालयस्य 33 दीक्षांत समारोहं दृश्य श्रव्य प्रणालिकया संबोधयिष्यति। अवैध धन निरीक्षण परया FATF इत्याख्यया वैश्विक वित्त पोषक संस्थया आतंकिनां वित्त पोषण परं पाकिस्तानं पुनरेकवारं धूसर सूच्यां निपातितम्। भारतेन इंग्लैण्डं विरुध्य तृतीयं अहमदाबाद क्रिकेट निकष द्वन्द्वं 10 क्रीडकैर्विजितम्। अपि च खेलो इण्डिया इत्याख्यायाः शीतर्तुकालिक क्रीडा श्रृंखलायाः द्वितीयं संस्करणम् अद्य जम्मू कश्मीरे गुलमर्गे समारभते। प्रधानमन्त्री अस्याः क्रीडामालिकायाः शुभारम्भम् उपलक्ष्य औद्घाटनिकम् उद्बोधनं प्रस्तोष्यति। इदानीं वार्ताः विस्तरेण। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽप्यस्माभिः सह सुरक्षाश्रयणाय संकल्पं स्वीकुर्वन्तु, मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री श्रीनरेन्द्र मोदी अद्य पूर्वाह्णे 11 वादने तमिलनाडोः डॉ MGR आयुर्विज्ञान विश्वविद्यालयस्य 33 दीक्षांत समारोहं दृश्य श्रव्य प्रणालिकया संबोधयिष्यति। समारोहेऽस्मिन् 17,500 छात्राः विभिन्नैः समुपाधिभिः समलंकरिष्यन्ते। अत्रावसरे तमिलनाडु राज्यपालः डॉ बनवारीलाल पुरोहितः अपि उपस्थास्यते। प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना निगदितं यद् नव विमान पत्तनानां विकासार्थं प्रशासनस्य प्रतिबद्धता, तस्य सागरमाला योजनायाः माध्यमेन दृष्टिगोचरीकर्तुं शक्यते। तेनोदीरितं यत् तमिलनाडु प्रदेशः देशस्य औद्योगिके विकासे महतीं भूमिकामावहति। श्रीमोदी गतदिवसे कोयम्बटूरस्य कोडिसिया व्यापार मेलक परिसरे समायोजिते एकस्मिन् भव्य समारोहे विभिन्न परियोजनानां समुद्घाटनोत्तरं स्वीयमुद्गारं प्रकटयति स्म। अवैध धन निरीक्षण परया FATF इत्याख्यया वैश्विक वित्त पोषक संस्थया आतंकिनां वित्त पोषण परं पाकिस्तानं पुनरेकवारं धूसर सूच्यां निपातितम्। एतच्च तथ्यं गतदिवसे एतत् संस्थाध्यक्षेण मार्कस प्लेयर वर्येण पेरिसे वार्ताहरान् सम्बोधयता प्रकाशमानीतम्। तेनोदीरितं यदेतस्यां दिशि इस्लामाबादेन इदानीमपि बहु कर्तव्यमवशिष्यते। भारतेन इंग्लैण्डं विरुध्य तृतीयम् अहमदाबाद क्रिकेट निकष द्वन्द्वं 10 क्रीडकैर्विजितम्। अनेन विजयेन सहैव आतिथेय दलेनैतेन क्रीडक निकष श्रृंखलायाः अस्याः एकं विरुध्य अंकद्वयेन अग्रेसरता लब्धा। ततः पूर्वं विश्वस्य महत्तमे अहमदाबादस्थ नरेन्द्र मोदी क्रीडा प्रांगणे भ्रमणकारिणा इंग्लैण्ड दलेन भारतस्य समक्षं विजयार्थं 49 धावनांकानां लघुतरं विजयलक्ष्यं प्रस्तुतम्। तच्च भारतेन कामपि क्रीडकहानिं विनैव अञ्जसा समासादितम्। खेलो इण्डिया इत्याख्यायाः शीतर्तुकालिक क्रीडा श्रृंखलायाः द्वितीयं संस्करणम् अद्य जम्मू कश्मीरे गुलमर्गे समारभते। प्रधानमन्त्री श्रीनरेन्द्र मोदी अस्याः क्रीडामालिकायाः शुभारम्भम् उपलक्ष्य अद्य प्रातः औद्घाटनिकम् उद्बोधनं प्रस्तोष्यति। पञ्चदिवसात्मके एतस्मिन् क्रीडायोजने देशस्य विभिन्नेभ्यः प्रान्तेभ्यः विभिन्नाः क्रीडकाः भागमावक्ष्यन्ति। इति वार्ताः।